नारायणीयं दशकं 3 श्लोकं 5 भवद्भक्तिः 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 स्फीता भवतु स्फीता भवतु स्फीता भवतु मम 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 स एव प्रशमयेत् स एव प्रशमयेत् स एव प्रशमयेत् सैव प्रशमयेत् सैव प्रशमयेत् सैव प्रशमयेत् भवद्भक्तिः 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 स्फीता भवतु स्फीता भवतु स्फीता भवतु मम सैव प्रशमयेत् मम सैव प्रशमयेत् मम सैव प्रशमयेत् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् अशेष क्लेश औघम् अशेष क्लेश औघम् अशेष क्लेश औघम् अशेष क्लेशौघम् अशेष क्लेशौघम् अशेष क्लेशौघम् न खलु हृदि न खलु हृदि न खलु हृदि सन्देहकणिका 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 अशेषक्लेशौघम् अशेषक्लेशौघम् न खलु हृदि न खलु हृदि न खलु हृदि सन्देहकणिका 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 अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता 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 भवतु मम सैव प्रशमयेत् भवतु मम सैव प्रशमयेत् भवतु मम सैव प्रशमयेत् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेत् न चेत् न चेत् व्यासस्य उक्ति व्यासस्य उक्ति व्यासस्य उक्ति तव च वचनं तव च वचनं तव च वचनं नैगमवचः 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 न चेत् व्यासस्य उक्तिः न चेत् व्यासस्य उक्तिः न चेत् व्यासस्य उक्तिः तव च वचनं तव च वचनं तव च वचनं नैगमवचः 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 न चेत् व्यासस्य उक्तिः न चेत् व्यासस्य उक्तिः न चेत् व्यासस्य उक्तिः तव च वचनं नैगमवचः तव च वचनं नैगमवचः तव च वचनं नैगमवचः न चेत् व्यासस्य उक्तिः तव च वचनं नैगमवचः न चेत् व्यासस्य उक्तिः
तव च वचनं नैगमवचः न चेत् व्यासस्य उक्तिः तव च वचनं नैगमवचः। भवेत् मिथ्या भवेत् मिथ्या भवेत् मिथ्या रथ्या पुरुष रथ्या पुरुष रथ्या पुरुष वचनप्रायं वचनप्रायं वचनप्रायम् अखिलम् अखिलम् अखिलं। भवेत् मिथ्या भवेत् मिथ्या भवेत् मिथ्या रथ्या पुरुष रथ्या पुरुष रथ्यात् पुरुष वचनप्रायम् अखिलं वचनप्रायमखिलं वचनप्रायमखिलं। भवेत् मिथ्या रथ्या भवेत् मिथ्या रथ्या भवेत् मिथ्या रथ्या पुरुषवचनप्रायमखिलं पुरुषवचनप्रायमखिलं पुरुषवचनप्रायमखिलं। भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं। न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं। न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं। भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेत् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत्। अशेषक्लेशौघं न खलु हृदि सन्देहकणिका अशेषक्लेशौघं न खलु हृदि सन्देहकणिका अशेषक्लेशौघं न खलु हृदि सन्देहकणिका अशेषक्लेशौघं न खलु हृदि सन्देहकणिका। भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका। न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं। न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेत् मिथ्या रथ्या पुरुषवचनप्रायमखिलं न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन् मिथ्या रथ्या पुरुषवचनप्रायमखिलं। भवद्भक्तिस्फीता
भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेत् मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवेद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलं भवेद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवेद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम्